ओम गुरुर्ब्रह्मा गुरुर्विष्णुर्गुरुर्देवो महेश्वरः गुरुः साक्षात् परं ब्रह्म तस्मै श्रीगुरवे नमः। श्रीगुरुभ्यो नमः। श्रीशैले च दयापात्रं धीभक्त्यादिगुणार्णवं यतीन्द्रप्रवणं वन्दे रम्यजामातरं मुनिं लक्ष्मीनादसमारम्भां नादयामुनमध्यमाम् अस्मदाचार्यपर्यन्तां वन्दे गुरुपरम्परां यो नित्यमच्युतपदाम्बुजयुग्मरुक्मा व्यामोहतस्तदितराणि तृणाय मेने अस्मद्गुरोर्भगवतोऽस्य दयैकसिन्धोः रामानुजस्य चरणौ शरणं प्रपद्ये। मातापिता युवतयस्तनया विभूतिः सर्वं यदेव नियमेन मदन्वयानाम् आद्यस्य न कुलपतेर्वकुलाभिरामं श्रीमत्तदङ्घ्रियुगलं प्रणमामि मूर्ध्ना भूतं सरश्च महदाह्वयभट्टनाथ श्रीभक्तिसारकुलशेखरयोगिवाहानं भक्त्राङ्घ्रिरेणुपरकालयतीन्द्रमिश्राणं श्रीमत्पराङ्कुशमुनिं प्रणतोऽस्मि नित्यम्। पितामहस्यापि पितामहाय प्राचेतसादेशफलप्रदाय श्रीभाष्यकारोत्तमदेशिकाय श्रीशैलपूर्णाय नमो नमस्तात्। ॐ शुक्लाम्भरधरं विष्णुं शशिवर्णं चतुर्भुजं प्रसन्नवदनं ध्यायेत् सर्वविघ्नोपशान्तये। यस्य द्विरदवक्त्राद्याः पारिषद्याः परशतं विघ्नं निघ्नन्ति सततं विश्वक्सेनं तमाश्रये। ज्ञानानन्दमयं देवं निर्मलस्फटिकाकृतिम् आधारं सर्वविद्यानां हयग्रीवमुपास्महे। रामाय रामभद्राय रामचन्द्राय वेधसे रघुनाथाय नाथाय सीताया पतये नमः। रामं लक्ष्मणपूर्वजं रघुवरं सीतापतिं सुन्दरं काकुत्स्थं करुणार्णवं गुणनिधिं विप्रप्रियं धार्मिकं राजेन्द्रं सत्यसन्धं दशरथतनयं श्यामलं शान्तमूर्तिं वन्दे लोकाभिरामं रघुकुलतिलकं राघवं रावणारिम् आपदामपहर्तारं दातारं सर्वसम्पदां लोकाभिरामं श्रीरामं भूयो भूयो नमाम्यहम्। गोष्पदीकृतवाराशिं मशकीकृतराक्षसं रामायण महामालारत्नं वन्दे नीलात्मजं मनोजवं मारुततुल्यवेगं जितेन्द्रियं बुद्धिमतां वरिष्ठं वातात्मजं वानरयूथमुख्यं श्रीरामदूतं शरणं प्रपद्ये। कूजन्तं राम रामेति मधुरं मधुराक्षरम् आरुह्य कविताशाखां वन्दे वाल्मीकिकोकिलम्। आपदामपहर्तारं दातारं सर्वसम्पदां लोकाभिरामं श्रीरामं भूयो भूयो नमाम्यहम्। त्वमस्मिन् कार्यनिर्योगे प्रमाणं हरिसत्तमा हनुमन्यत्नमास्थाय दुःखक्षयकरो भव। ततो रावणनीताया सीताया शत्रुकर्षणः येष पदमन्वेष्टुं चारणाचरिते पथि। ततो रावणनीताया सीताया शत्रुकर्षणः येष पदमन्वेष्टुं चारणाचरिते पदि। दुष्करं निष्प्रतिद्वन्द्वं चिकीर्षन् कर्मवानरः समुदग्रशिरोग्रीवो गवां पतिरिवाभवौ अधवैडूर्यवर्णेषु शाद्वलेषु महाबलः धीरः सलिलकल्पेषु विचचार यथा सुखं द्विजान् वित्रासयन् धीमानुरसा पादपान् हरन्
मृगांसु सुबाहुन् मृगांसु सुबाहुन्निघ्नन् प्रवृद्ध इव केसरी नीललोहितमाञ्जिष्टपत्रवर्णैः स्वभावविहितैश्चित्रैर्धातुभिः समलङ्कृतं कामरूपिभिराविष्टमभीक्ष्णं सपरिच्छदैः यक्षकिन्नरगन्धर्वैर्देवकल्पैश्च पन्नगैः सतस्य गिरिवर्यस्य तले नागवरायुते तिष्ठन् कपिवरस्तत्र हृदे नाग इवाभवौ स सूर्याय महेन्द्राय पवनाय स्वयंभुवे भूतेभ्यश्चाञ्जलिं कृत्वा चकार गमने मतिम् अञ्जलिं प्राण्मुखकृत्वा पवनायात्मयोनये ततो विवृद्धे गन्तुं दक्षिणो दक्षिणान्दिशं प्लवङ्गप्रवरैर्दृष्टः प्लवने कृतनिश्चयः ववृद्धे रामवृद्ध्यर्थं समुद्र इव पर्वसु निष्प्रमाणशरीरः सन् लिलङ्घयुषुरर्णवम् बाहुभ्यां पीडयामास शरणाभ्यां च पर्वतम् स च चालाचलश्चापि मुहूर्तं कपिपीडितः तरूणां पुष्पिताग्राणां सर्वं पुष्पमसातयत् तेन पादपमुक्तेन पुष्पौघेन सुगन्धिना सर्वतः संवृतः शैलो बभौ पुष्पमयो यथा तेन चोत्तमवीर्येण पीड्यमानः स पर्वतः सलिलं सम्प्रसुस्रावमदं मत्त इव द्विपः पीड्यमानस्तु बलिना महेन्द्रस्तेन पर्वतः रीतेर्निर्वर्तयामास काञ्चनाञ्जनराजतीः मुमोच च शिलाशैलो विशालाः समनशिलाः मध्यमेनार्चिषा जुष्टो धूमराजिरिवानलः गिरिना पीड्यमानेन पीड्यमानानि सर्वतः गुहाविष्टानि भूतानि विनेदुर्विकृतैश्वरैः समः सत्त्वसन्नादः शैलपीडानिमित्तजः पृथिवीं पूरयामास दिशश्चोपवनानि च शिरोभिः पृथिवीः सर्पां व्यक्तस्वस्तिकलक्षणैः वमन्तः पावकं घोरं ददंसुर्दशनैः शिलाः तास्तदा सविष्टैर्दुष्टाः कुपितैस्तैर्महाशिलाः जज्ज्वलुपावकोद्दीप्ता बिबिदुश्च सहस्रदा यानि चौषधजालानि तस्मिन् जातानि पर्वते विषग्नान्यपि नागानां न सेकुः शमितं विषं विद्यतेयं गिरिर्भूतैरिति मत्वा तपस्विनः त्रस्ता विद्याधरास्तस्मादुत्पेतुस्त्रीगणैः सह पानभूमिगतं हित्वा हैवमासवभाषणं पात्राणि च महर्षाणि करकां च हिरण्मयानं लेह्यानुच्चावचान् भक्ष्यान् मांसानि विविधानि च अर्षभानि च चर्माणि खड्गां च कनकसरूणं कृतकण्ठगुणाः क्षीभा रक्तमाल्यानुलेपनाः रक्ताक्षा पुष्कराक्षाश्च गगनं प्रतिपेदिरे हारनूपुरकेयूरपारिहार्यधरास्त्रियाः विस्मिताः सस्मितास्तस्तुराकाशे रमणैः सह दर्शयन्तो महाविद्यां विद्याधरमहर्षयः सहितास्तस्तुराकाशे वीक्षां चक्रुश्च पर्वतं शुश्रुवश्च तदा शब्दमृषीणां भावितात्मनां चराणानां च सिद्धानां स्थितानां विमलेऽम्बरे एष पर्वतसङ्कासो हनुमान् मारुतात्मजः
तितीर्षति महावेगः समुद्रं मकरालयं रामार्धं वानरार्धं च चिकीर्षन् कर्म दुष्करं समुद्रस्य परं पारं दुष्प्रापं प्राप्तुमिच्छति इति विद्याधरा श्रुत्वा वचस्तेषां महात्मनां तमप्रमेयं ददृशुः पर्वते वानरर्षभं दुदुवे च स रोमाणि च कम्पे चाचलोपमः ननादसुमहानादं सुमहानिवतो यदः आनुपूर्व्येण वृत्तं च लाङ्गूलं रोमविश्चितम् उत्पतिष्यन् विचिक्षेप पक्षिराज इवोरगं तस्य लाङ्गूलमाविद्धमात्तवेगस्य पृष्ठतः ददृशे गरुडेनेव ह्रियमाणो महोरगः बाहु संस्तब्धयामास महापरिगसन्निभौ ससाद च कपिकट्यां चरणौ सञ्चुकोच च संहृत्य च भुजौ श्रीमांस्तदैव च शिरोधरां तेजः सत्त्वं तदा वीर्यमाविवेश स वीर्यवान् मार्गमालोकयन् दूर्ध्वं प्रणिहिते क्षणः रुरोधहृदये प्राणानाकाशमवलोकयन् पद्भ्यां दृढमवस्थानं कृत्वा स कपिकुञ्जरः निकुञ्चकर्णौ हनुमानुत्पतिष्यन्महाबलः वानरान् वानरश्रेष्ठ इदं वचनमब्रवीत् यदा राघवनिर्मुक्तः सरस्वचनविक्रमः गच्छेत्तद्वद्गमिष्यामि लङ्कां रावणपालितां न हि द्रक्ष्यामि यदि तां लङ्कायां जनकात्मजाम् अनेनैव हि वेगेन गमिष्यामि सुरालयं यदि वा त्रिदिवे सीतां न द्रक्ष्याम्यकृतश्रमः बद्ध्वा राक्षसराजानमानयिष्यामि रावणं सर्वदा कृतकार्योऽहमेष्यामि सह सीतया आनयिष्यामि वा लङ्कां समुत्पाट्य स रावणाम् एवमुक्त्वा तु हनुमान् वानरान् वानरोत्तमः उत्पपाधात वेगेन वेगवान् विचारयन् सुपर्णमिव चात्मानं मेने स कपिकुञ्जरः समुत्पतति तंस्तिस्तु वेगात्तेन गरोहिणः संहृत्य विटपान् सर्वान् समुत्पेतुः समन्ततः समत्तको यष्टिविकान् पादपान् पुष्पशालिनः उद्वहन्नूरुवेगेन जगाम विमलेऽम्बरे ऊरुवेगोत्तदा वृक्षा मुहूर्तं कपिमन्वयुः प्रस्थितं दीर्घमध्वानं स्वबन्धुमिव बान्धवाः तमूरुवेगोन्मदिताः शालाश्चान्येन गोत्तमाः अनुजग्मुर्हनुमन्तं सैन्या इव महीपतिं सुपुष्पिताग्रैर्बहुभिः पादपैरन्वितः कपिः हनुमान् पर्वताकारो बभूवाद्भुतदर्शनः सारवन्तोदये वृक्षाण्यमञ्जन् लवणाम्बसी भयादिव महेन्द्रस्य पर्वतावरुणालये स नानाकुसुमैकेर्णः कपिस्साङ्कुरकोरकैः सुसुभे मेघसङ्काशः कद्योतैरिव पर्वतः विमुक्तास्तस्य वेगेन मुक्त्वा पुष्पाणि ते द्रुमाः अवसेर्यन्त सलिले निवृत्ताः सहृदो यदा लघुत्वेनोपपन्नं तद्विचित्रं सागरे पतत् द्रुमाणां विविधं पुष्पं कपिवायुसमीरितं ताराचितमिवाकाशं प्रबभौ स महार्णवः पुष्पौघेनानुबन्धेन नानावर्णेन वानरः पुष्पौघेनानुबन्धेन नानावर्णेन वानरः
पुष्पौघेनानुबद्धेन नानावर्णेन वानरः बभौ मेघ इवाकाशे विद्युद्घनविभूषितः तस्य वेगसमुद्धूतैः पुष्पैस्तोयमदृश्यत ताराभिरभिरामाभिरुदिताभिरवाम्बरं तस्याम्बरगतो बाहू दुदृशा ते प्रसारितौ पर्वताग्रात् विनिष्क्रान्तौ पञ्चास्या विवपन्नगौ पिबन्निबभौ श्रीमान् सोर्मिमालं महार्णवम् पिपासुरिवशाकाशं ददृशे स महाकपिः तस्य विद्युत्प्रभाकारे वायुमार्गानुसारिणः नयने विप्रकाशे ते पर्वतस्ताविवानलौ पिङ्गे पिङ्गाक्षमुख्यस्य बृहति परिमण्डले चक्षुषी सम्प्रकाशे ते चन्द्रसूर्याविबोधितौ मुखन्नासिकया तस्य ताम्रया ताम्रमाभवौ सन्ध्यया समविस्पृष्टं यदा सूर्यस्य मण्डलं लाङ्गूलं च समाविद्धं प्लवमानस्य शोभते अम्बरे वायुपुत्रस्य चक्रद्वय इवोच्चितः लाङ्गूलचक्रेण महान् शुक्लदंष्ट्रो नीलात्मजः व्यरोचत महाप्राज्ञः परिवेशीव भास्करः स्निग्धे सेनाभिताम्रेण रराजस महाकपिः महता दारितेनेव गिरिर्गैरिकधातुना तस्य वानरसिंहस्य प्लवमानस्य सागरम् कक्षान्तरगतो वायुर्जीमूत इव गर्जति के यदा निपतन् कुल्याम् के यदा निपतन्त्युल्काव्युत्तरान्ताद्विनिसृता दृश्यते सानुबन्धा च तदा स कपिकुञ्जरः पतत्पतङ्गसङ्कासो व्यायतः सुसुवे कपिः प्रवृद्ध इव मातङ्गः कक्षया बध्यमानया उपरिष्ठाच्चरीरेण छायया चावगाढया सागरे मारुताविष्टा नौरिवासीत्तदा कपिः यं यं देशं समुद्रस्य जगाम स महाकपिः ससतस्योरुवेगेन सोन्माद इव लक्ष्यते सागरस्योर्मिजालानामुरसा शैलवर्ष्मणा अभिघ्नंस्तु महावेगः पुप्लुवे स महाकपिः कपिवातश्च बलवान् मेघवातश्च निःसृतः सागरं भीमनिर्घोषं कम्पयामास तुर्भृशं विकर्षन्नूर्मिजालानि बृहन्ति लवणाम्भसि पुप्लुवे कपिशार्दूलो विकिरन्निवरोदसी मेरुमन्धरसङ्काशानुद्धतान् स महार्णवे अतिक्रामन्महावेगस्तरङ्गान् गणयन्निव तस्य वेगसमुद्धूतं जलं स जलदं तदा अम्बरस्तं विबभ्राज्य शारदाभ्रमिवाततं तिमिनक्रजुषा कूर्मा दुष्यन्ते विवृतास्तदा वस्त्रापकर्षणेनेव शरीराणि शरीरिणां प्लवमानं समीक्ष्यादभुजङ्गाः सागरालयाः व्योम्नितं कपिशार्दूलं सुपर्ण इति मे निरे दशयोजनविस्तीर्णा 30 योजनमायता छाया वानरसिंहस्य जले चारुतरा भवतु श्वेताभ्रगणराजीव वायुपुत्रानुगामिनी तस्य सा सुशुभे छाया वितता लवणाम्भसि सुशुभे च महातेजा महाकायो महाकपिः वायुमार्गे निरालम्बे पक्षवानिव पर्वतः येनासौ याति बलवान् वेगेन कपिकुञ्जरः तेन मार्गेण सहसा द्रोणीकृत इवार्णवः
अपाते पक्षिसङ्गानां पक्षिराज इवा बभौ हनुमान् मेघजालानि प्रकर्षन् मारुतो यथा पाण्डुरारुणवर्णानि नीलवाञ्जिष्टकानि च कपिना कृष्यमानानि महाभ्रानि चकाशिरे प्रविशन्नभ्रजालानि निष्पतंश्च पुनः पुनः प्रच्छन्नश्च प्रकाशश्च चन्द्रमा इव लक्ष्यते प्लवमानं तु तं दृष्ट्वा प्लवङ्गं त्वरितं तदा ववर्षुः पुष्पवर्षाणि देवगन्धर्वदानवाः ततापनहितं सूर्यप्लवन्तं वानरोत्तमं सिसेवे च तदा वायुरामकार्यार्थसिद्धये ऋषयस्तुष्टुवश्चैनं प्लवमानं विहाय स जगुश्च देवगन्धर्वा प्रशंसन्तो महौजसं नागाश्चतुष्टुर्यक्षा रक्षांसि विबुधाखगाः प्रेक्ष सर्वे कपिवरं सहसा विगतक्लमं तस्मिन् प्लवगशार्दूले प्लवमाने हनूमति यक्ष्वाकुकुलमानार्दे चिन्तयामास सागरः साहाय्यं वानरेन्द्रस्य यदि नाहं हनूमतः करिष्यामि भविष्यामि सर्ववाच्यो विवक्षताम् अहमिक्ष्वाकुनादेन सगरेण विवर्धितः इक्ष्वाकुशशिवश्चायं नावसीदितुमर्हति तदा मया विधातव्यं विश्रमेत यथा कपिः शेषञ्च मयि विश्रान्तः सुखेनातिपतिष्यति इति कृत्वा मतिं साध्वीं समुद्रश्चन्नमम्भसि हिरण्यनाभं मैनाकमुवाच गिरिसत्तमं त्वमिहासुरसङ्घानां पातालतलवासिनां देवराज्ञा गिरिश्रेष्ठपरिगः सन्निवेशितः त्वमेषां जातवीर्याणां पुनरेवोत्पतिष्यतां पातालस्य प्रमेयस्य द्वारमावृत्य तिष्ठसि तिर्यगोर्ध्वमदश्चैव शक्तिस्ते शैलवर्धितुं तस्मात् सञ्चोदयामि त्वामुत्तिष्ठ गिरिसत्तमा स एष कपिशार्दूलस्त्वामुपर्येति वीर्यवान् हनुमान् रामकार्यार्थं भीमकर्माखमाप्लुतः अस्य साह्यं मया कार्यमिक्ष्वाकुकुलवर्तिनः मम हीक्ष्वाकवः पूज्या परं पूज्यतमास्तव कुरु साचिव्यमस्माकं ननः कार्यमतिक्रमेतुं कर्तव्यमकृतं कार्यं सतां मन्युमुदीरयेतुं सलिलादोर्ध्वमुत्तिष्ठतिष्ठत्वेष कपिस्त्वयि अस्माकमदितिश्चैव पूज्यश्च प्लवतां वरः चामीकरमहानाभदेवगन्धर्वसेविता हनुमान् त्वयि विश्रान्तस्ततः शेषं गमिष्यति काकुत्स्थस्यान्नृशंस्यंश्च मैथिल्याश्च विवासनं श्रमं च प्लवगेन्द्रस्य समीक्षोत्तातुमर्हसि हिरण्यनाभो मैनाको निशम्य लवणाम्बसः उत्पपातजलातूर्णं महाद्रुमलतायुतः ससागरजलं भित्त्वा बभूवाभ्युत्थितस्तदा यदा जलधरं भित्त्वा दीप्तरश्मिर्दिवाकरः समहात्मा मुहूर्तेन पर्वतः सलिलावृतः दर्शयामास शृङ्गानि सागरेण नियोजितः शातकुम्भमयैः शृङ्गैः सकिन्नरमहोरगैः आदित्योदयसङ्काशैरालिकद्भिरिवाम्बरं तप्तजाम्बूनदैः शृङ्गैः पर्वतस्य समुत्थितैः आकाशं शस्त्रसङ्काशमभवत् काञ्चनप्रभम्
जातरूपमयै शृङ्गैर्भ्राजमाणैः स्वयं प्रभैः आदित्यशतसङ्काचः सोऽभवद्गिरिसत्तमः समुत्थितमसङ्गेन अनुमानग्रतस्थितं मध्यलवनतो यस्य विघ्नोऽयमिति निश्चितः सतमुच्छ्रितमत्यर्धं महावेगो महाकपिः उरसा पातयामास जीमूतमिव मारुतः सततापातितस्तेन कपिना पर्वतोत्तमः बद्ध्वा तस्य कपेर्वेगं जहर्ष च ननन्द च तमाकाशगतं वीरमाकाशे समुपस्थितः प्रीतो हृष्टमना वाक्यमब्रवीत् पर्वतः कपिं मानुषं धारयन् रूपमात्मनः शिखरे स्थितः दुष्करं कृतवान् कर्म त्वमिदं वानरोत्तमा निपत्य मम शृङ्गेषु विश्रमस्व यदा सुखं राघवस्य कुले जातैरुदरि परिवर्धितः सत्त्वान् रामहिते युक्तं पत्यच्च इति सागरः कृते च प्रकृतिकर्तव्यमेष धर्मः सनातनः सोऽयं त्वत्प्रतिकाराद्दे त्वत्तः सन्मानमर्हति त्वन्निमित्तमनेनाहं बहुमानात् प्रचोदितः तिष्ठत्वं हरिशार्दूलमयि विश्रम्य गम्यताम् योजनानां शतं चापि कपिरेष समाप्लुतः तव सानुषु विश्रान्तक्षेषं प्रक्रमतामिति तव सानुषु विश्रान्तः शेषं प्रक्रमतामिति तदिदं गन्धवस्वादु कन्दमूलफलं बहु तस्मास्वाद्य हरिश्रेष्ठ विश्रान्तोऽनुगमिष्यसि अस्माकमपि सम्बद्धः कपिमुख्यत्वतयास्ति वै प्रख्यातस्त्रिषु लोकेषु महागुणपरिग्रहः वेगवन्तप्लवन्तो ये प्लवगा मारुतात्मजा तेषां मुख्यतमं मन्ये त्वामहं कपिकुञ्जर अतिदिक्किल पूजार्हः पाकृतोऽपि विजानत धर्मं जिज्ञासमानेन किं पुनस्त्वादृशे महान् त्वं हि देववरिष्ठस्य मारुतस्य महात्मनः पुत्रस्तस्यैव वेगेन सदृशः कपिकुञ्जर पूजिते त्वयि धर्मज्ञपूजां प्राप्नोति मारुतः तस्मात् त्वं पूजनीयो मे शृणु चाप्यत्र कारणम् पूर्वं कृतयुगे तात पर्वता पक्षिणो भवन् ते विजग्मुर्दिशः सर्वा गरुडानिलवेगिनः ततस्तेषु प्रयातेषु देवसङ्गासहर्षिभिः भूतानि च वयं जग्मुस्तेषां पतनशङ्कया ततः क्रुद्धः सहस्राक्षः पर्वतानां शतक्रतुः पक्षां चिच्छेदवज्रेण तत्र सहस्रशः समामुपागतः क्रुद्धो वज्रमुद्यम्य देवराट् ततोऽहं सहसा क्षिप्तः श्वसनेन महात्मना अस्मिन् लवनतो ये च प्रक्षिप्तप्लवगोत्तमा गुप्तपक्षसमग्रश्च तव पित्राभिरक्षितः ततोऽहं मानयामि त्वां मान्यो हि मम मारुतः त्वया मे ह्येष सम्बद्धः कपिमुख्यमहागुणः अस्मिन्नेवं गते कार्ये सागरस्य ममैव च प्रीतिं प्रीतमना कर्तुं त्वमर्हसि महाकपे श्रमं मोक्षाय पूजां च गृहाण कपिसत्तमा प्रीतिं च बहुमन्यस्व प्रीतोऽस्मि तव दर्शनात् एवमुक्तः
कपिश्रेष्ठतन्नगोत्तममब्रवीतु प्रीतोऽस्मि कृतमातिथ्यं मन्युरेषोपनीयताम् त्वरते कार्यकालो मे अहश्चाप्यतिवर्तते प्रतिज्ञा च मया दत्ता नस्तातव्यमिहान्तरे इत्युक्त्वा पाणिना शैलमालभ्य हरिपुङ्गवः जगामाकाशमाविश्य वीर्यवान् प्रहसन्निव सपर्वतसमुद्राभ्यां बहुमानादवेक्षितः पूजितश्चोपपन्नाभिराशीर्भिरनिलात्मजः अदोर्ध्वं दूरमुत्प्लुत्य हित्वा शैलमहार्णवौ पितुस्पन्तानमास्ताय जगाम विमलेऽम्बरे भूयश्चोर्ध्वगतिं प्राप्य गिरिं तमवलोकयन् वायुसूनुर्निरालम्बे जगाम विमलेऽम्बरे तद्वितीयं हनुमतो दृष्ट्वा कर्मसु दुष्करं प्रशंसुसुराः सर्वे सिद्धाश्च परमर्षयः देवताश्चाभवन् हृष्टा तत्रस्तास्तस्य कर्मणा काञ्चनस्य सुनाभस्य सहस्राक्षश्च वासवः उवाच वचनं धीमां परितोषात् सगद्गतम् सुनाभं पर्वतश्रेष्ठं स्वयमेव शचीपतिः हिरण्यनाभशैलेन्द्रपरितुष्टोऽस्मि ते वृषम् अभयं ते प्रयच्छामि तिष्ठ सौम्य यदा सुखं साह्यं कृतं ते सुमहद्विक्रान्तस्य हनूमतः क्रमतो योजनशतं निर्भयस्य भये सति रामस्यैष हि दूत्येन याति दाशरथेर्हरिः सत्क्रियां कुर्वता तस्य तोषितोऽस्मि दृढं त्वया ततः प्रहर्षमगवत् विपुलं पर्वतोत्तमः देवतानां पतिं दृष्ट्वा परितुष्टं शतक्रतुं स वै दत्तवरशैलो बभूवावस्थितस्तदा हनूमां च मुहूर्तेन व्यतिचक्रामसागरं ततो देवाः स गन्धर्वाः सिद्धाश्च परमर्षयः अब्रुवन् सूर्यसङ्काशां सुरसान्नागमातरम् अयं वातात्मजः श्रीमान् प्लवते सागरोपरि हनूमान्नाम तस्य त्वं मुहूर्तं विघ्नमाचर राक्षसं रूपमास्ताय सुघोरं पर्वतोपमं तं शाकरालं पिङ्गाक्षं वक्त्रं कृत्वा नभस्समं बलविच्चामहे ज्ञातुं भूयच्चास्य पराक्रमं त्वां विजेष्यत्युपायेन विषादं वा गमिष्यति एवमुक्ता तु सा देवी दैवतैरपि सत्कृतां समुद्रमध्ये सुरसा बिभ्रति राक्षसं वपुः विकृतं च विरूपं च सर्वस्य च भयावहं प्लवमानं हनूमन्तमावृत्येदमुवाचः मम भक्ष्यप्रदिष्टस्त्वमीश्वरैर्वानरर्षभ अहं त्वा भक्षयिष्यामि प्रविशेदं ममाननम् एवमुक्तः सुरसया प्राञ्जलिर्वानरर्षभः प्रवृष्टवदनः श्रीमानिदं वचनमब्रवीतुं रामो दाशरथिर्नाम प्रविष्टो दण्डकावनं लक्ष्मणेन सह भ्रात्रा वैदेह्या चापि भार्यया अन्यकार्यविषक्तस्य बद्धवैरस्य राक्षसैः तस्य सीताहृता भार्या रावणेन यशस्विनी तस्याः सकाशं दूतोऽहं गमिष्ये रामशासनात् कर्तुमर्हसि रामस्य साह्यं विषयवासिनीम् अथवा मैथिलीं दृष्ट्वा रामं चाक्लिष्टकारिणम् आगमिष्यामि ते वक्त्रं सत्यं प्रतिशृणोमि ते एवमुक्ता हनुमता सुरसा कामरूपिणी अब्रवीन्नातिवट्टेन्मां
कश्चिदेषवरो मम दीर्घजिह्वं तद्दृष्ट्वा व्याधितं त्वास्यं वायुपुत्रः सुबुद्धिमान् दीर्घजिह्वं सुरसया सुघोरं नरकोपमं ससंक्षिप्यात्मनः कायं जीमूत इव मारुतिः तस्मिन्मुहूर्ते हनुमान् बभूवाङ्गुष्ठमात्रकः सोऽविपत्यासु तद्वक्त्रं निष्पत्य च महाजवः अन्तरिक्षे स्थितः श्रीमानिदं वचनमब्रवीतुं प्रविष्टोऽस्मि हि ते वक्त्रं दाक्षायणि नमोऽस्तु ते गमिष्ये यत्र वैदेही सत्यश्चासीद्वरस्तव तं दृष्ट्वा वदनान्मुक्तं चन्द्रं राहुमुखादिव अब्रवीत्सुरसा देवी स्वेन रूपेण वानरम् अर्धसिद्ध्यै हरिश्रेष्ठ गच्छ सौम्य यदा सुखं समानयस्व वैदेहीं राघवेन महात्मना तत्तृतीयं हनुमतो दृष्ट्वा कर्म सुदुष्करं साधु साध्विति भूतानि प्रशंसुस्तदा हरिम् प्रशंसुस्तदा हरिं ससागरमनादृश्यमभ्येत्य वरुणालयं जगामाकाशमाविश्य वेगेन गरुडोपमः सेविते वारिधाराभिः पतगैश्च निषेविते चरिते कैशिकाचार्यैरैरावत निवेशिते सिंहकुञ्जरशार्दूलपतगोरगवाहनैः विमानैः सम्पतद्भिश्च विमलैः समलङ्कृते वज्राशनिसमाघातैः पावकैरुपशोभिते कृतपुण्यैर्महाभागैः स्वर्गजिद्विरलङ्कृते वहता हव्यमत्यब्दं सेविते चित्रभानुना ग्रहनक्षत्रचन्द्रार्कतारागणविभूषिते महर्षिगणगन्धर्वनागयक्षसमाकुले विविक्ते विमले विश्वे विश्वावसुनिषेविते देवराजगजाक्रान्ते चन्द्रसूर्यपथे शिवे विताने जीवलोकस्य वितते ब्रह्मनिर्मिते बहुशः सेविते वीरैर्विद्याधरगणैर्वरैः जगामवायुमार्गे तु गरुत्मानिव मारुतिः प्रदुष्यमानः सर्वत्र हनुमान् मारुतात्मजः वेजयम्भरं निरालम्बं लम्बपक्ष इवाद्रिराटुं प्लवमानं तु तं दृष्ट्वा सिंहिका नाम राक्षसी मनसा चिन्तयामास प्रवृद्धा कामरूपिणीम् अद्य दीर्घस्य कालस्य भविष्याम्यहमासिता इदं हि मे महस्सत्त्वं शिरस्य वशमागतम् इति सञ्चित्य मनसा छायामस्य समाक्षिपतु छायायां गृह्यमाणायां चिन्तयामास वानरः समाक्षिप्तोऽस्मि सहसा पङ्गुकृतपराक्रमः प्रतिलोमेन वातेन महानौरिवसागरे तिर्यगोर्ध्वमदश्चैव वीक्षमाणस्ततः कपिः ददर्श समहस्सत्त्वमुत्थितं लवणाम्बसीं तद्दृष्ट्वा चिन्तयामास मारुतिर्विकृताननं कपिराजेन कथितं सत्त्वमद्भुतदर्शनम् छायाग्राहि महावीर्यं तदिदं नात्र संशयः सतां बुद्ध्वार्धतत्त्वेन सिंहिकां मतिमान् कपिः व्यवर्धत महाकायः प्रावृषीवमलाहकः तस्य साकायमुद्वीक्ष्य वर्धमानं महाकपेः वक्त्रं प्रसारयामास पातालान्तरसन्निभम् गणराजीव गज्जन्ति वानरं समविद्रवतु सददर्श ततस्तस्या विवृतं सुमहन्मुखं
कायमात्रं च मेधावी मर्माणि च महाकपिः स तस्याविरुते वक्त्रे वज्रसंहननः कपिः संक्षिप्य मुहुरात्मानं निष्पपात महाबलः आस्ये तस्या निमज्जन्तं ददृशस्यद्दचारणाः ग्रस्यमाणं यदा चन्द्रं पूर्णं पर्वणि राहुणा ततस्तस्या नकैस्तेक्षैर्मर्माण्युत्कृत्य वानरः उत्पपादात वेगेन मनः सम्पात विक्रमः तां तु दृष्ट्वा च धृत्या च दाक्षिण्येन निपात्य हि सकपिप्रवरो वेगाद् ववृद्धे पुनरात्मवान् हृतहृस्ता हनुमता पपात विदुराम्भसि स्वयंभुवेव हनुमान् सृष्टस्तस्या निपातने तां हतां वानरेण सुपतितां वीक्ष्य सिंहिकां भूतान्याकाशचारीणी तमूचु प्लवगोत्तमं भीममद्य कृतं कर्म महस्सत्त्वं त्वया हतं सादयार्दमविप्रेतमरिष्टं प्लवतां वर यस्य त्वेतानि चत्वारि वानरेन्द्र यदा तव धृतिर्दृष्टिर्मतिर्दाक्ष्यं सकर्मसु न सीदति सतैः सम्भावितपूज्यः प्रतिपन्नप्रयोजनः जगामाकाशमाविश्य पन्नगासनवत्कपिः प्राप्तभूयिष्टपारस्तु सर्वतः प्रतिलोकयन् योजनानां शतस्यान्ते वनराजिन् ददर्श च पतन्नेव विविधद्रुमभूषितं द्वीपं शाकामृगश्रेष्ठो मलयोपवनानि च सागरं सागरानूपं सागरानूपजान्द्रुमाणं सागरस्य च पत्नीनां मुखान्यपि विलोकयन् समहामेघसङ्काशं समीक्ष्यात्मानमात्मवान् निरुन्धन्तमिवाकाशं चकारमतिवान्मतिं कायवृद्धिं प्रवेगं च मम दृष्ट्वैव राक्षसाः मयि कौतूहलं कुर्युरिति मेने महाकपिः ततः शरीरं संक्षिप्य तन्महीधरसन्निभं पुनः प्रकृतिमापेदे वीतमोह इवात्मवान् तद्रूपमतिसंक्षिप्य हनुमान् प्रकृतौ स्थितः त्रीन् क्रमानिव विक्रम्य बलिवीर्यहरो हरिः सचारुणानाविधरूपधारी परं समासाद्य समुद्रतीरं परैरशक्य प्रतिपन्नरूपः समीक्षितात्मा समवेक्षितार्धः ततः सलम्बस्य गिरे समृद्धे विचित्रकूटे निपपातकूटे सकेतकोद्दालकनारिकेले महाद्रिकूटप्रतिमो महात्मा ततस्तु सम्प्राप्य समुद्रतीरं समीक्ष्य लङ्कां गिरिवर्यमूर्ध्नीं कपिस्तु तस्मिन्निपपात पर्वते विधूय रूपं व्यदयन् मृगद्विजान् ससागरं दानवपन्नगायुतं बलेन विक्रम्य महोर्मिमालिनं निपत्य तीरे च महोदरेस्तदा ददर्श लङ्काममरावतीमिव ससागरं दानवपन्नगायुतं बलेन विक्रम्य महोर्मिमालिनं निपत्य तीरे च महोदरेस्तदा ददर्श लङ्काममरावतीमिव इत्यार्षे श्रीमद् रामायणे वाल्मीकीये आदिकाव्ये सुन्दरकाण्डे प्रथमः सर्गः। आपदामपहर्तारं दातारं सर्वसम्पदां लोकाभिरामं श्रीरामं भूयो भूयो नमाम्यहम्। त्वमस्मिन् कार्यनिर्योगे प्रमाणं हरिसत्तमम् हनुमन्यत्नमास्ताय दुःखक्षयकरो भव।
ससागरमनादृश्यमतिक्रम्य महाबलः त्रिकूटशिखरे लङ्कां स्थिता स्वस्तो ददर्शः ससागरमनादृश्यमतिक्रम्य महाबलः त्रिकूटशिखरे लङ्कां स्थितां स्वस्तो ददर्शः ततः पादपमुक्तेन पुष्पवर्षेण वीर्यवान् अभिवृष्टस्त्यतस्तत्र बभौ पुष्पमयो यथा योजनानां शतश्रीमांस्तेध्वाप्युत्तमविक्रमः अनिश्वसन् कपिस्तत्र नग्लानिमधिगच्छति शतान्यहं योजनानां क्रमेयं सुबुहुन्यपि किं पुनः सागरस्यान्तं सङ्ख्यातं शतयोजनं स तु वीर्यवतां श्रेष्ठप्लवतामपि चोत्तमः जगामवेगान् लङ्कान् लङ्घयित्वा महोदधिं शाद्वलानि च नीलानि गन्धवन्ति वनानि च गण्डवन्ति च मध्येन जगामनगवन्ति च शैलांश्च तरुसंच्छन्नान् वनराजेश्च पुष्पिताः अभिचक्राम तेजस्वी हनुमान् प्लवगर्षभः स तस्मिन्नचले तिष्ठन् वनान्युपवनानि च स नगाग्रे च तां लङ्कां ददर्श पवनात्मजः सरलान् कर्णिकारां च खर्जूरां च सुपुष्पितान् प्रियलान् मुचुलिन्दां च कुटजान् केतकानपि प्रियङ्गोन् गन्धपूर्णां च नीपान् सप्तश्चदांस्तथा असनान् कोविदारांश्च करवीरांश्च पुष्पितान् पुष्पभारनिबद्धां च तदा मुकुलितानपि पादपान् विहगाकीर्णान् पवनाधूतमस्तकान् हंसकारण्डवाकीर्णावापि पद्मोत्पलायुताः आक्रीडान् विविधान् रम्यान् विविधां च जलाशयान् सन्ततान् विविधैर्वृक्षैः सर्वत्र फलपुष्पितैः उद्यानानि च रम्यानि ददर्श कपिकुञ्जरः समासाद्य च लक्ष्मीवान् लङ्कां रावणपालितां परिकाभिः सपद्माभिः सोत्पलाभिरलङ्कृतां सीतापहरणार्थेन रावणेन सुरक्षितां समन्ताद्विचरद्भिश्च राक्षसैरुग्रधन्विभिः काञ्चनेनावृतां रम्यां प्राकारेण महापुरीं गृहैश्च ग्रहसङ्कासैः शारदाम्बुदसन्निभैः पाण्डराभिप्रतोल्लीभिरच्चाभिरभिसंवृताम् अट्टालकशताकीर्णां पताकाध्वजमालिनीं तोरणैः काञ्चनैर्दिव्यैर्लतापङ्क्तिविचित्रितैः ददर्श हनुमान् लङ्कां दिवि देवपुरीमिव गिरिमूर्ध्निस्थितां लङ्कां पाण्डुरैर्भवनैः शुभैः ददर्श स कपिश्रेष्ठपुरमाकाशगं यदा पालितां राक्षसेन्द्रेण निर्मितां विश्वकर्मणा प्लवमानामिवाकाशे ददर्श हनुमान् पुरीं वप्रप्राकारजघनां विपुलाम्बुनवाम्बरां शतघ्निशूलकेशान्तामट्टालकवतंसकां मनसे वृतान् लङ्कान् निर्मितां विश्वकर्मणा द्वारमुत्तरमासाद्य चिन्तयामास वानरः कैलासशिखरप्रख्यामालिखन्तीमिवाम्बरं दीयमानामिवाकाशमुच्छ्रितैर्भवनोत्तमैः
सम्पूर्णां राक्षसैर्घोरैर्नागैर्भोगवतीमिव अचिन्त्यां सुकृतां स्पष्टां कुबेराद्युष्पितां पुरा दंष्ट्रभिर्बहुभिः शूरैः शूलपट्टिसपाणिभिः रक्षितां राक्षसैर्घोरैर्गुहामासीविषैरिव तस्याश्च महतीं गुप्तीं सागरं च निरीक्ष्य सः रावणं च रिपुं क्रूरं चिन्तयामास वानरः आगत्यापेह हरयो भविष्यन्ति निरर्धकाः न हि युद्धेन वै लङ्का शक्या जेतुं सुरैरपि इमां तु विषमां दुर्गां लङ्कां रावणपालितां प्राप्यापि स महाबाहुः किं करिष्यति राघवः अवकाशो न सान्त्वस्य राक्षसेष्वभिगम्यते न दानस्य न वेदस्य नैव युद्धस्य दृश्यते चतुर्धामेव हि गतिर्वानराणां महात्मनां वालिपुत्रस्य नीलस्य मम राज्ञश्च धीमतः यावज्ञानामि वैदेहीं यदि जीवति वानवां तत्रैव चिन्तयिष्यामि दृष्ट्वा तां जनकात्मजां ततः स चिन्तयामास मुहूर्तं कपिकुञ्जरः गिरिशृङ्गे स्थितस्तस्मिन् रामस्याभ्युदये रतः अनेन रूपेण मया न शक्या रक्षसां पुरीं प्रवेष्टुं राक्षसैर्गुप्ता क्रूरैर्बलसमन्वितैः उग्रौजसो महावीर्या बलवन्तश्च राक्षसाः वञ्चनीया मया सर्वे जानकीं परिमार्गताम् लक्ष्येन रूपेण रात्रौ लङ्कापुरी मया प्रवेष्टुं प्राप्तकालं मे कृत्यं साधयितुं महत् तां पुरीं तादृशीं दृष्ट्वा दुरादर्शां सुरैः हनुमां चिन्तयामास विनिश्चित्य मुहुर्मुहुः केनोपायेन पश्येऽहं मैथिलीं जनकात्मजाम् अदृष्टो राक्षसेन्द्रेण रावणेन दुरात्मना न विनश्येत् कदं कार्यं रामस्य विदितात्मनः एकामेकश्च पश्येयं रहिते जनकात्मजां भूताश्चार्धा विपद्यन्ते देशकालविरोधिताः विक्लवं धूतमासाद्य तमः सूर्योदये यथा अर्धानर्धान्तरे बुद्धिर्निश्चितापि न शोभते घातयन्ति हि कार्याणि धूताः पण्डितमानिनः न विनश्येत् कथं कार्यं वैक्लव्यं न कथं भवेत् लङ्घनं च समुद्रस्य कदन्नु न वृथा भवेत् मयि दृष्ट्वेतु रक्षोऽपि रामस्य विदितात्मनः भवेद्व्यर्थमिदं कार्यं रावणानर्धमिच्छतः न हि शक्यं क्वचित् स्थातुमविज्ञातेन राक्षसैः अपि राक्षसरूपेण किमुतान्येन केनचित् वायुरप्यत्र नाज्ञातश्चिरेदिति मतिर्मम न ह्यस्त्यविदितं किञ्चिद् राक्षसानां बलीयसाम् इहाहं यदि तिष्ठामि स्वेन रूपेण संवृतः विनाशमुपयास्यामि भर्तुरर्धश्च हीयते तदहं स्वेन रूपेण रजन्यां ह्रस्वतां गतः लङ्कामधिपतिस्यामि राघवस्यार्धसिद्धये रावणस्य पुरीं रात्रौ प्रविश्य सुदुरासदां विचिन्वन् भवनं सर्वं द्रक्ष्यामि जनकात्मजाम् इति सञ्चिन्त्य हनुमान् सूर्यस्यास्तमयं कपिः आचकाङ्क्षे तदा वीरो वैदेह्यादर्शनोत्सुकः
सूर्ये चास्तङ्गते रात्रौ देहं संक्षिप्य मारुतिः वृषदंशकमात्रः सन् बभूवाद्भुतदर्शनः प्रदोषकाले हनुमां स्तोर्णमुत्प्लुत्य वीरवान् प्रविवेशपुरीं रम्यां सुविभक्तमहापथां प्रासादमाला विततां स्तम्भैः काञ्चनराजतैः शातकुम्भमयैर्जालैर्गन्धर्वनगरोपमां सप्तभूमाष्टभूमैश्च सददर्श महापुरीं तलैस्फटिकसङ्कीर्णैः कार्तस्वरविभूषितैः वैडूर्यमणिचित्रैश्च मुक्ताजालविभूषितैः तलैः सुषुभिरेतानि भवनान्यत्र रक्षसां काञ्चनानि विचित्राणि तोरणानि च रक्षसां लङ्कामुद्योतयामासु सर्वतः समलङ्कृताम् अचिन्त्यामद्भुताकारां दृष्ट्वा लङ्कां महाकपिः आसीद्विषण्णो हृष्टश्च वैदेह्या दर्शनोत्सुकः सपाण्डुरोद्विद्दविमानमालिनीं महार्हजाम्बूनदजालतोरणां यशस्विनीं रावणबाहुपालितां क्षपाचरैर्भीमबलैः समावृतां चन्द्रोऽपि सा चिव्यमिवास्य कुर्वंस्तारागणैर्मध्यगतो विराजन् ज्योत्स्नावितानेन वितत्य लोकमुत्तिष्ठतेनैकसहस्ररश्मिः शङ्खप्रभं क्षीरमृणालवर्णमुद्गच्छमानं व्यवस्वासमानं ददर्श चन्द्रं स हरिप्रवीरपूपोप्लूयमानं सरसीवमांसम् शङ्खप्रभं क्षीरमृणालवर्णमुद्गच्छमानं व्यवभासमानं ददर्श चन्द्रं स हरिप्रवीरपोप्लूयमानं सरसीवहंसम् इत्यार्षे श्रीमद् रामायणे वाल्मीकीये आदिकाव्ये सुन्दरकाण्डे द्वितीयः सर्गः। आपदामपहर्तारं दातारं सर्वसम्पदां लोकाभिरामं श्रीरामं भूयो भूयो नमाम्यहम्। त्वमस्मिन् कालनिर्योगे प्रमाणं हरिसत्तमा हनुमन्यत्नमास्थाय दुःखक्षयकरो भव। सलम्बशिखरे लम्बे लम्बतो यदसन्निभे सत्त्वमास्ताय मेधावी हनुमान् मारुतात्मजः। सलम्बशिखरे लम्बे लम्बतो यदसन्निभे सत्त्वमास्ताय मेधावी हनुमान् मारुतात्मजः। निशिलङ्कां महासत्त्वो विवेशकपिकुञ्जरः रम्यकाननतो याढ्यां पुरीं रावणपालितां शारदाम्बुदरप्रक्यैर्भवनैरुपशोभितां सागरोपमुनिर्घोषां सागरानिलसेवितां सुपुष्टबलसङ्गुष्टां यदैव विटपावतीं चारुतोरणनिर्यूहां पाण्डुरद्वारतोरणां भुजगाचरितां गुप्तां शुभां भोगवतीमिव तां सविद्युद्घनाकीर्णां ज्योतिर्मार्गनिवेशितां निषेवितां मन्दमारुतसञ्चारां यदेन्द्रस्यामरावतीं शातकुम्भेन महता प्राकारेणाभिसंवृतां किङ्किणीजालघोषाभिः पताकाभिरलङ्कृताम् आसाद्य सहसा वृष्टप्राकारमभिपेदितां प्राकारमधिपेदिवान् विस्मया हृष्टहृदयः पुरीमालोकस्य सर्वतः जाम्बूनदमयैर्द्वारैर्वैडूर्यकृतवेदिकैः वज्रस्फटिकमुक्ताभिर्मणिकुट्टिबभूषितैः तप्तहाटकनिर्यूहैर्राजतामलपाण्डुरैः वैडूर्यकृतसोपानैः स्फाटिकान्तरपांशुभिः चारुसञ्जवनोपेतैः कमिवोत्पतितैः शुभैः क्रौञ्चबर्हिणसङ्गुष्टैर्राजहंसनिवेशितैः तूर्याभरणनिर्घोषैः सर्वतः प्रतिनादिताम् वस्वोकसारा प्रतिमां तां वीक्ष्य नगरीं ततः
कमिवोत्पतितां लङ्कां जहर्ष हनुमान् कपिः तां समेक्ष्य पुरीं रम्यां राक्षसाधिपतेः शुभाम् अनुत्तमामृद्धियुतां चिन्तयामास वीर्यवान् नेयमन्येन नगरी शक्या दर्शयितुं बलात् रक्षिता रावणबलैरुद्यता युधधारिभिः कुमुदाङ्गदयोर्वापि सुषेणस्य महाकपेः प्रसिद्धेयं भवेद्भूमिर्मयीन्दद्विविधयोरपि विवस्वतस्तनूजस्य अरेश्च कुशपर्वणः वृक्षस्य केतुमूलस्य मम चैव गतिर्भवेत् समीक्षतु महाबाहु राघवस्य पराक्रमम् लक्ष्मणस्य च विक्रान्तमभवत् प्रीतिमान् कपिः तां रत्नवसनोपेतां गोष्ठागारावतंसकां यन्त्रागारस्तनीवृद्धां प्रमदामिव भूषितां तान्नष्टतिमिरां दीपैर्भास्वरैश्च महागृहैः नगरीं राक्षसेन्द्रस्य ददर्श स महाकपिः अदसा हरिशार्दूलं प्रविशन्तं महाबलं नगरे स्वेन रूपेण ददर्श पवनात्मजं सातं हरिवरं दृष्ट्वा लङ्का रावणपालिता स्वयमेवोत्थिता तत्र विकृताननदर्शना पुरस्तात् कपिवर्यस्य वायुसूनोरतिष्ठत मुञ्चमाना महानादमब्रवीत् पवनात्मजं कस्त्वं केन च कार्येण इह प्राप्तो वनालयां कथयस्वेह यत्तत्त्वं यावत् प्राणाधरन्ति ते न शक्यं खल्वियं लङ्कां प्रवेष्टुं वानरत्वया रक्षिता रावणबलैरभिगुप्ता समन्ततः अदतामब्रवीद्वीरो हनुमानग्रतस्थितां कथयिष्यामि ते तत्त्वं यन्मां त्वं परिपृच्छसि का त्वं विरूपनयना पुरद्वारेव तिष्ठसि किमद्दञ्चापि मां रुद्ध्वा निर्वस्त्ययति दारुणाम् अनुमद्वचनं श्रुत्वा लङ्का सा कामरूपिणीम् उवाच वचनं कृत्वा परुषं पवनात्मजम् अहं राक्षसराजस्य रावणस्य महात्मनः आज्ञाप्रतीक्षा दुर्दर्शा रक्षामि नगरीमिमां न शक्या मामवज्ञाय प्रवेष्टुं नगरी त्वया अद्य प्राणैः परित्यक्तस्वप्स्यसे निहतो मया अहं हि नगरी लङ्का स्वयमेव प्लवङ्गमा सर्वतः परिरक्षामि हेतत्कथितं मया लङ्काया वचनं श्रुत्वा हनुमान् मारुतात्मजः यत्नवान् स हरिश्रेष्ठस्त्यतः शैल इवापरः सतां स्त्रीरूपविकृतां दृष्ट्वा वानरपुङ्गवः आवभाषेदमेधावी सत्त्ववान् प्लवगर्षभः द्रक्ष्यामि नगरीं लङ्कां साट्टप्राकारतोरणाम् इत्यद्यमिह सम्प्राप्तः परं कौतूहलं हि मे वनान्युपवनानीह लङ्कायाः काननानि च सर्वतो गृहमुख्यानि द्रष्टुमागगनं हि मे तस्य तद्वचनं श्रुत्वा लङ्का सा कामरूपिणी भूय एव पुनर्वाक्यं बभाषे परुषाक्षरं मामनिर्जित्य दुर्बुद्धे राक्षसेश्वरपालिता न शक्यमद्य ते द्रष्टुं पुरीयं वनराधमां ततः स कपिशार्दूलस्तामुवाच निशाचरीं दृष्ट्वा पुरीमिमां भद्रे पुनर्यास्ये यदा गतं ततः कृत्वा महानादं सा वै लङ्का भयावहं तलेन वानरश्रेष्ठं ताडयामास वेगिता ततः स कपिशार्दूलो लङ्कया ताडिते वृशं ननाद सुमहानादं वीर्यवान् पवनात्मजः
ततः संवर्तयामास वामहस्तस्य सोऽङ्गुलीः मुष्टिनाभिजगानैनां हनुमान् क्रोधमूर्छितः स्त्री चेति मन्यमानेन नातिक्रोधः स्वयं कृतः सा तु तेन प्रहारेण विह्वलाङ्गी निशाचरी पपात सहसा भूमौ विकृताननदर्शनां ततस्तु हनुमान् प्राज्ञस्तां दृष्ट्वा विनिपातितां कृपाञ्चकार तेजस्वी मन्यमानस्त्रियन्तु तां ततो वै वृषसंविघ्ना लङ्का सा गद्गताक्षरम् उवाच गर्वितं वाक्यं हनुमन्तं प्लवङ्गमम् प्रसीद सुमहाबाहु त्रायस्व हरिसत्तमा समये सौम्य तिष्ठन्ति सत्त्ववन्तो महाबलाः अहं तु नगरी लङ्का स्वयमेव प्लवङ्गमा निर्दिताहं त्वया वीरविक्रमेण महाबलाम् इदं तु तद्यं शृणु वै ब्रुवन्त्या मे हरीश्वर स्वयंभुवा पुरा दत्तं वरदानं यदा मम यदा त्वां वानरः कश्चिद्विक्रमाद्वशमानयेतुं तदा त्वया हि विज्ञेयं रक्षसां भयमागतम् स हि मे समयः सौम्य प्राप्तोऽद्य तव दर्शनात् स्वयंभू विहितः सत्यो न तस्यास्त्यव्यतिक्रमः सीतानिमित्तं राज्ञस्तु रावणस्य दुरात्मनः रक्षसां चैव सर्वेषां विनाशः समुपागतः तत्प्रविश्य हरिश्रेष्ठपुरीं रावणपालिताम् विदस्व सर्वकार्याणि यानीह वाञ्छसि प्रविश्य चापोपहतां हरीश्वरशुभां पुरीं राक्षसमुख्यपालितां यदृच्छया त्वं जनकात्मजां सतीं विमार्ग सर्वत्र गतो यदा सुखं प्रविश्य चापोपहतां हरीश्वरां शुभां पुरीं राक्षसमुख्यपालितां यदृच्छया त्वं जनकात्मजां सतीं विमार्ग सर्वत्र गतो यथा सुखम् इत्यार्षे श्रीमद् रामायणे वाल्मीकीये आदिकाव्ये सुन्दरकाण्डे तृतीयः सर्गः। आपदामपहर्तारं दातारं सर्वसम्पदां लोकाभिरामं श्रीरामं भूयो भूयो नमाम्यहम् त्वमस्मिन् कार्यनिर्योगे प्रमाणं हरिसत्तमां हनुमन्यत्नमास्थाय दुःखक्षयकरो भव स निर्जित्य पुरीं श्रेष्ठां लङ्कान्तां कामरूपिणीं विक्रमेण महातेजा हनुमान् कपिसत्तमः स निर्जित्य पुरीं श्रेष्ठां लङ्कान्तां कामरूपिणीं विक्रमेण महातेजा हनुमान् कपिसत्तमः अद्वारेण महाबाहुप्राकारमविपुप्लुवे निशिलङ्कां महासत्त्वो विवेश कपिकुञ्जरः प्रविश्य नगरीं लङ्कां कपिराजहितं करः चक्रेदपादं सव्यं च शत्रूणां सतुमूर्धनीं प्रविष्टः सत्त्वसम्पन्नो निशायां मारुतात्मजः समहापदमास्ताय मुक्ता पुष्पविराजितम् ततस्तु तां पुरीं लङ्कां रम्यामभिययौ कपिः असितोत्कृष्टनिनदैस्तूर्यघोषपुरःसरैः वज्राङ्कुशशनिकाशैश्च वज्रचालविभूषितैः गृहमुख्यैः पुरी रम्या बभासे द्यौरिवाम्बुदैः प्रज्ज्वाल तदा लङ्का रक्षोगणगृहैः शुभैः सिताभ्रसदृशैः चित्रैः पद्मस्वस्तिकसंस्थितैः वर्धमानगृहैश्चापि सर्वतः सुविभूषितां तां चित्रमाल्याभरणां कपिराजहितङ्करः राघवार्धं चरन् श्रीमान् ददर्श च ननन्द च भवनं गच्छन् ददर्श पवनात्मजः विविधाकृतिरूपाणि भवनानि ततस्ततः
शुश्रावमधुरं गीतं तस्थानस्वरभूषितं स्त्रीणां मदसमृद्धानां दिविशाप्सरसामिव शुश्रावकाञ्चीनिनदं नूपुराणाञ्च निस्वनं सोपाननदांश्चैव भवनेषु महात्मनाम् आस्फोटितनिनादां चक्ष्वेलितां च ततस्ततः शुश्रावजपतां तत्र मन्त्रान् रक्षो गृहेषु वै स्वाध्यायनिरतां चैव यातु दानान् ददर्शसः रावणस्तव संयुक्तान् गज्जतो राक्षसानपि राजमार्गं समाहृत्य स्थितं रक्षो बलं महत् ददर्श मध्यमे गुल्मे रावणस्य चरान् बहून् दीक्षितान् जटिलान् मुण्डान् गोजिनाम्बरवाससः दर्भमुष्टिप्रहरणानग्निकुण्डायुधांस्तदा कूटमुद्गरपाणिं च दण्डायुधधरानपि एकाक्षानेककर्णां च लम्बोदरपयोधरान् करालान् भुग्नवक्त्रां च विकटान् वामनांस्तदा धन्विनिखड्गिनश्चैव शतघ्नीमुसलायुधान् परिगोत्तमहस्तां च विचित्रकवचोज्ज्वलान् नातिस्तूलान्नातिकृशान्नातिदीर्घातिह्रस्वकान् नातिगौरान्नातिकृष्णान्नातिकुब्जान्न वामनान् विरूपान् बहुरूपां सस्वरूपां ससुवच्चसः ध्वजीन् पताकिनश्चैव ददर्श विविधायुधान् शक्तिवृक्षायदांश्चैव पट्टिशासनिधारिणः क्षेपणीपाशहस्तां स ददर्श स महाकपिः स्रग्विनस्त्वनुलिप्तां स वराभरणभूषितान् नानावेशसमायुक्तान् यदा स्वैरगतान् बहून् तीक्ष्णशूलधरांश्चैव वज्रिनश्च महाबलान् शतसहस्रमव्यग्रमारक्षं मध्यमं कपिः रक्षोऽधिपतिनिर्दिष्टं ददर्शान्तःपुराग्रतः स तदा तद्गृहं दृष्ट्वा महाहाटकतोरणं राक्षसेन्द्रस्य विख्यातमद्रिमूर्ध्नि प्रतिष्ठितं पुण्डरीकावतंसाभिः परिकाभिः समावृतं प्राकारावृतमत्यन्तं ददर्श स महाकपिः त्रिविष्टपनिभं दिव्यं दिव्यनादविनादितं वाजिहेशितसङ्गुष्टं नादितं भूषणैस्तदा रथैर्यानैर्विमानैश्च तदा हयगजैः शुभैः वारणैश्च सुदुद्धंतैः श्वेताभ्रनिचयोपमैः भूषितं रुचिरद्वारं मत्तैश्च मृगपक्षिभिः रक्षितं सुमहावीर्यैर्यातु दानैः सहस्रशः राक्षसाधिपतेर्गुप्तमाविवेश महाकपिः स हेमजाम्बूनदचक्रवालं महार्हमुक्तामणिभूषितान्तं पराध्यकालागरुचन्दनाक्तं स रावणान्तःपुरमाविवेश स हेमजाम्बूनदचक्रवालं महार्हमुक्तामणिभूषितान्तं पराध्यकालागरुचन्दनाक्तं स रावणान्तःपुरमाविवेश। इत्यार्षे श्रीमद् रामायणे वाल्मीकीये आदिकाव्ये सुन्दरकाण्डे चतुर्दश सर्गः। आपदामपहर्तारं दातारं सर्वसम्पदां लोकाभिरामं श्रीरामं भूयो भूयो नमाम्यहं। त्वमस्मिन् कार्यनिर्योगे प्रमाणं हरिसत्तमां अनुमन्यत्तमास्ताय दुःखक्षयकरो भव। ततः समध्यं गतमं सुमन्तं ज्योत्स्नावितानं महदुद्वमन्तं ददर्श धीमान् दिवि भानुमन्तं गोष्ठे वृषं मत्तमिव भ्रमन्तं। ततः समध्यं गतमं सुमन्तं ज्योत्स्नावितानं महदुद्वमन्तं ददर्श धीमान् दिवि भानुमन्तं गोष्ठे वृषं मत्तमिव भ्रमन्तं।
लोकस्य पापानि विनाशयन्तं महोदधिं शापि स्वमेधयन्तं भूतानि सर्वाणि विराजयन्तं ददर्शति तत्सीतां सुमदाभियान्तं या भाति लक्ष्मीर्भुवि वन्दरस्ता तदा प्रदोऽप्विशेषु च सागरस्ता तदैव तोयेषु च पुष्करस्ता रराजसा चारुणिकनिशाकरस्ता हंसो यदा राजतपञ्जरस्तः सिंहो यदा मन्दरकन्दरस्तः वीरो यदा गर्वितकुञ्जरस्तः चन्द्रोऽपि बभ्राज तदाम्बरस्तः तितः ककुद्मानिव तीक्ष्णशृङ्गो महाचलश्वेत इवोच्चशृङ्गः अस्तीव जाम्बूनदबद्धशृङ्गो रराजचन्द्रपरिपूर्णशृङ्गः विनष्टसीताम्बुतुषारपङ्को महाग्रहग्राहविनष्टपङ्कः प्रकाशलक्ष्म्याश्रयनिर्मलाङ्को रराजचन्द्रो भगवान् शशाङ्कः शिलातलं प्राप्य यदा मृगेन्द्रो महारणं प्राप्य यदा गजेन्द्रः राज्यं समासाद्य यदा नरेन्द्रस्तदा प्रकाशो विरराजचन्द्रः प्रकाशचन्द्रोदयनष्टदोषः प्रवृद्धरक्षपिशिताशदोषः रामाभिरामीरितचित्तदोषः स्वर्गप्रकाशो भगवान् प्रदोषः तन्त्रीस्वनाकर्णसुखा प्रवृत्ताः स्वपन्ति नार्यप्रतिभिः सुवृत्ताः नक्तञ्चराश्चापि तदा प्रवृत्ताः विहर्तुमद्यद्भुतरौद्रवृत्ताः मत्तप्रमत्तानि समाकुलानि रदास्वभद्रासनसङ्कुलानि वीरश्रिया चापि समाकुलानि ददर्श धीमान् सकपिकुलानि परस्परं चाधिकमाक्षिपन्ति भुजांश पीना नदि विक्षिपन्ति मत्तप्रलापा नदिकं क्षिपन्ति मत्तानि चान्योनमधिक्षिपन्ति रक्षांसि वक्षांसि च विक्षिपन्ति गात्राणि कान्तासु च विक्षिपन्ति रूपाणि चित्राणि च विक्षिपन्ति दृढानि चापानि च विक्षिपन्ति ददर्शकान्ताश्च समालभन्त्यः तदा परास्तत्र पुनः स्वपन्त्यः सुरूपवक्त्राश्च तदा हसन्त्यः क्रुद्धा पराश्चापि विनिश्वसन्त्यः महागजैश्चापि तदा नदद्भिः सुपूजितैश्चापि तदा सुसद्भिः रराजवीर्यश्च विनिश्वसद्भिः हृदो भुजङ्गैरिव निःश्वसद्भिः बुद्धिप्रदानान् रुचिराभिधानान् संसद्ददानान् जगतप्रदानान् नानाविधानान् रुचिराभिधानान् ददर्श तस्यां पुर्यातुदानान् ननन्ददृष्ट्वा स च तान् स्वरूपान् नानागुणानात्मगुणानुरूपान् विद्योतमानान् स तदानुरूपान् ददर्शकांश्च पुनर्विरूपान् ततो वरार्हाः विशुद्धभावाः तेषां श्रेयस्तत्र महानुभावाः प्रियेषु पानेषु च सक्तभावाः ददर्श तारा इव सुप्रभावाः श्रिया ज्वलन्ते स्त्रपयोपगूढाः निशीदकाले रमणोपगूढाः ददर्श काश्चित् प्रमदोपगूढाः यदा विहङ्गाः कुसुमोपगूढाः अन्या पुनर्हर्म्यतलोपविष्टाः तत्र प्रियां केषु सुखोपविष्टाः भर्तुप्रिया धर्मपरा विनिविष्टाः ददर्श धीमान् मदनाभिविष्टाः अप्रावृता काञ्चन राजिवर्णाः काश्चित् पराद्यास्तपनीयवर्णाः पुनश्च काश्चित् शतलक्ष्मवर्णाः कान्तप्रहीना रुचिराङ्गवर्णाः ततः प्रियान् प्राप्य मनोभिरामान् सुप्रीतियुक्त्वा प्रसमीक्ष्य रामाः गृहेषु हृष्टा परमाभिरामाः हरिप्रवीरः स ददर्श रामाः चन्द्रप्रकाशाश्च हि वक्त्रमालाः वक्त्राक्षिपक्ष्माश्च सुनेत्रमालाः
विभूषणानां च ददर्शमालाः शताह्रदानामिव चारुमालाः न त्वेव सीतां परमाभिजातां प्रतिष्ठिते राजकुले प्रजातां लतां प्रफुल्लामिव साधुजातां ददर्श तन्वी मनसाभिजातां सनातने वर्त्मनि सन्निविष्टां रामे क्षणान्तां मदनाभिविष्टां भर्तुर्मनश्रीमदनुप्रविष्टां स्त्रीभ्यो वराभ्यश्च सदा विशिष्टां उष्णार्दितां सानुसृतास्त्रकण्ठीं पुरावरार्होत्तमनिष्ककण्ठीं सुजातपक्ष्मामभिरक्तकण्ठीं वने प्रणुत्तामिव नीलकण्ठीम् अव्यक्तरेखामिव चन्द्ररेखां पांसु प्रदिग्धामिव हेमरेखां क्षतप्ररूढामिव भानरेखां वायुप्रभिन्नामिव मेघरेखां सीतामपश्यन्मनुजेश्वरस्य रामस्य पत्नीं वदतां वरस्य बभूव दुःखाभिहतश्चिरस्य प्लवङ्गमो मन्द इवाचिरस्य सीतामपश्यन्मनुजेश्वरस्य रामस्य पत्नीं वदतां वरस्य बभूव दुःखाभिहतश्चिरस्य प्लवङ्गमो मन्द इवाचिरस्य। इत्यार्षे श्रीमद् रामायणे वाल्मीकीये आदिकाव्ये सुन्दरकाण्डे पञ्चमः सर्गः। आपदामपहर्तारं दातारं सर्वसम्पदां लोकाभिरामं श्रीरामं भूयो भूयो नमाम्यहम्। त्वमस्मिन् कार्यनिर्योगे प्रमाणं हरिसत्तमाम् अनुमन्यत्नमास्ताय दुःखक्षयकरो भव। सनिकामं विमानेषु विषन्नः कामरूपधृत् विचचार पुनर्लङ्का लाघवेन समन्वितः। सनिकामं विमानेषु विषन्नः कामरूपधृत् विचचार पुनर्लङ्कां लाघवेन समन्वितः। आससादातलक्ष्मीवान् राक्षसेन्द्रनिवेशनं प्राकारेणार्कवर्णेन भास्वरेणाभिसंवृतं रक्षितं राक्षसैर्घोरैः सिंहैरिव महद्वनं समीक्षमाणो भवनं चकासे कपिकुञ्जरः रूप्यकोपहितैश्चित्रैः तोरणैर्हेमभूषितैः विचित्राभिश्च रक्ष्याभिर्द्वारैश्च युजैर्वृतं गजास्थितैर्महामात्रैः शूरैश्च विगतश्रमैः उपस्थितमसंहार्यैर्हयैः स्यन्दनयायिभिः संहव्याघ्रतनुत्राणैर्दान्तकाञ्चनराजतैः घोषवद्भिर्विचित्रैश्च सदा विचरितं रथैः बहुरत्नसमाकीर्णं पराद्यासनभाजनं महारथसमावासं महारथमहास्वनं दुष्यैश्च परमोदारैस्तैस्तैश्च मृगपक्षिभिः विविधैर्बहुसहस्रैः परिपूर्णं समन्ततः विनीतैरन्तपालैश्च रक्षोभिश्च सुरक्षितं मुख्याभिश्च वरस्त्रेभिः परिपूर्णं समन्ततः मुदितप्रमदारत्नं राक्षसेन्द्रनिवेशनं वराभरणसंह्रादैः समुद्रस्वननिस्वनं तद्राजगुणसम्पन्नं मुख्यैश्चागरुचन्दनैः महाजनैः समाकीर्णं सिंहैरिव महद्वनं भेरीमृदङ्गाभिरुतं शङ्खघोषनिनादितं नित्यार्चितं पर्वहुतं पूजितं राक्षसैः सदा समुद्रमिव गम्भीर्यं समुद्रमिव निस्वनं महात्मनो महाद्वेष्म महारत्नपरिच्छदम् महारत्नसमाकीर्णं ददर्श स महाकपिः विराजमानं वपुषा गजास्वरदसङ्कुलं लङ्काभरणमित्येव सोमन्यत महाकपिः चचार हनुमान् तत्र रावणस्य समीपतः गृहाद् गृहं राक्षसानामुद्यानानि च वानरः
वीक्षमाणो ह्यसंत्रस्तः प्रासादां च चचारसः अवप्लुत्य महावेगप्रहस्तस्य निवेशनं ततोऽन्यत्पुप्लुवे वेश्महापार्श्वस्य वीर्यवान् अधमेघप्रतीकाशं कुम्भकर्णनिवेशनं विभीषणस्य च तदा पुप्लुवे स महाकपिः महोदरस्य च गृहं विरूपाक्षस्य चैव हि व्युद्युज्जिह्वस्वभवनं विद्युन्मालेस्तदैव च वज्रदंशस्य च तदा पुप्लुवे स महाकपिः सुकस्य च महातेजाः सारणस्य च धीमतः तदा चेन्द्रजितो वेश्म जगाम हरियूदपः जम्बुमालेः सुमालेश्च जगाम हरिसत्तमः रश्मिकेतोश्च भवनं सूर्यशत्रोस्तदैव च वज्रकायश्च च तदा पुप्लुवे स महाकपिः धूम्राक्षस्य सम्पातैर्भवनं मारुतात्मजः व्युद्युद्रूपस्य भीमस्य गणस्य विगणस्य च सुकनाकस्य वक्रस्य शटस्य विकटस्य च ह्रस्वकर्णस्य दंष्ट्रस्य रोमशस्य च रक्षसः ह्रस्वकर्णस्य दंष्ट्रस्य रोमशस्य च रक्षसः युद्धोन्मत्तस्य मत्तस्य ध्वजग्रीवस्य रक्षसः व्युद्युज्जिह्वेन्द्रजिह्वानां तदा हस्तिमुखस्य च करालस्य पिशाचस्य शोणिताक्षस्य चैव हि क्रममाणक्रमेणैव हनुमान् मारुतात्मजः तेषु महार्हेषु भवनेषु महायशः तेषामृद्धिमता वृद्धिं ददर्श स महाकपिः सर्वेषां समतिक्रम्य भवनानि समन्ततः आससादातलक्ष्मीवान् राक्षसेन्द्रनिवेशनं रावणस्योपसायुन्यो ददर्श हरिसत्तमः विचरन् हरिशार्दूलो राक्षसीर्विकृते क्षणाः शूलमुद्गरहस्ताश्च शक्तितोमरधारिणीः ददर्श विविधान् गुल्मान् तस्य रक्षपते गृहे राक्षसांश महाकायान् नानाप्रहरणोद्यतान् रक्तान् श्वेतांश्रितांश्चापि हरींश्चापि महाजवान् कुलीनान् रूपसम्पन्नान् गजान् गजारुजान् निष्ठितान् गजशिक्षायामैरावतसमान्युधीं निहन्त्रोन् परसैन्यानां गृहे तस्मिन् ददर्श सः क्षरतश्च यदा मेघान् स्रवतश्च यदा गरीन् मेघस्तनितनिर्घोषान् दुर्दर्शान् समरे परैः सहस्रं वाहिनीस्तत्र जाम्बूनदपरिष्कृताः ये मजालपरिच्छन्नास्तरुणादित्यसन्निभाः ददर्श राक्षसेन्द्रस्य रावणस्य निवेशने शिबिका विविधाकाराः सकपिर्मरुतात्मजः लतागृहाणि चित्राणि चित्रशालागृहाणि च क्रीडागृहाणि चान्यानि दारुपर्वतकानपि कामस्य गृहकं रम्यं दिवागृहकमेव च ददर्श राक्षसेन्द्रस्य रावणस्य निवेशने समन्दरगिरिप्रख्यं मयूरस्थानसङ्कुलं ध्वजयष्टिभिराकीर्णं ददर्श भवनोत्तमम् अनेकरत्नसङ्कीर्णं निधिजालसमावृतं धीरनिष्ठितकर्मान्तं गृहं भूतपतेरिव अर्चिर्भिश्चापि रत्नानां तेजसा रावणस्य च विरराजात तद्वेश्म रश्मिवानिव रश्मिभिः जाम्बूनदमयान्येव शयनान्यासनानि च भाजनानि च मुख्यानि ददर्श हरियूदपः मद्वासवकृतक्लेदं मणिभाजनसङ्कुलं मनोरममसंवादं कुबेरभवनं यथा नूपुराणां च घोषेण काञ्चीनां निनदेन च
मृदङ्गतलघोषैश्च घोषवद्भिर्निवादितं प्रासादसङ्घातयुतं स्त्रीरत्नशतसङ्कुलं सुव्योढकक्षं हनुमान् प्रविवेश महागृहं प्रासादसङ्घातयुतं स्त्रीरत्नशतसङ्कुलं सुव्योढकक्षं हनुमान् प्रविवेश महागृहम्। इत्यार्षे श्रीमद् रामायणे वाल्मीकीये आदिकाव्ये सुन्दरकाण्डे 6 सर्गः। आपदामपहर्तारं दातारं सर्वसम्पदां लोकाभिरामं श्रीरामं भूयो भूयो नमाम्यहम्। त्वमस्मिन् कार्यनिर्योगे प्रमाणं हरिसत्तमा हनुमन्यत्नमास्ताय दुःखक्षयकरो भव। एवमेतत्पुरावृत्तम् आख्यानं भद्रवस्तुवः प्रह्याहरत विश्रब्दं बलं विष्टो प्रवर्धतां लाभस्तेषां जयस्तेषां कुतस्तेषां पराभवः येषामिन्दीवरस्यामो हृदये सुप्रतिष्ठितः काले वर्षतु पर्जन्यः पृथिवी सस्यशालिनी देशोऽयं क्षोभरहितो ब्राह्मणाः सन्तु निर्भयाः कावेरी वर्धतां काले काले वर्षतु वासवः श्रीरङ्गनाज्जयतु श्रीरङ्गश्रीश्च वर्धतां स्वस्ति प्रजाभ्यः परिपालयन्तां न्यायेन मार्गेण महीं महिषाः गोब्राह्मणेभ्यः स्वमस्तु नित्यं लोकाः समस्ताः सुखिनो भवन्तु लोकाः समस्ताः सुखितो भवन्तु लोकाः समस्ताः सुखिनो भवन्तु। आपदामपहर्तारं दातारं सर्वसम्पदां लोकाभिरामं श्रीरामं भूयो भूयो नमाम्यहम्। त्वमस्मिन् कार्यनिर्योगे प्रमाणं हरिसत्तमा हनुमन्यत्नमास्थाय दुःखक्षयकरो भव। यदक्षरपदभ्रष्टं मात्राहीनं च यद्भवेत् तत्सर्वं क्षम्यतां देव नारायण नमोऽस्तु ते। विसर्गबिन्दुमात्राणि पदपादाक्षराणि च न्यूनानि चातिरिक्तानि क्षमस्व पुरुषोत्तमः। कायेन वाचा मनसेन्द्रियैर्वा बुद्ध्यात्मना वा प्रकृते स्वभावात् करोमि यद्यः सकलं परस्मै नारायणायेति समर्पयामि श्रीमन्नारायणायेति समर्पयामि। सर्वं श्रीकृष्णार्पणमस्तु। श्रीरघुनन्दन परब्रह्मणे नमः। ॐ शान्तिः शान्तिः शान्तिः।